सर्वरक्षाकरदत्तात्रेयस्तोत्रम्। भूतप्रेतपिशाचाद्य यस्य स्मरणमात्रतः दूरादेव पलायन्ते दत्तात्रेयं नमामि तम्। यन्नामस्मरणाद्दैन्यं पापं तापश्च नश्यति भीतिग्रहार्तिदुःस्वप्नं दत्तात्रेयं नमामि तम्। ददृस्फोटककुष्ठादि महामारी विसूचिका नश्यन्त्यन्येऽपि रोगाश्च दत्तात्रेयं नमामि तम्। सङ्गजादेशकालोत्तापि साङ्क्रामिका गदाः शाम्यन्ति यत्स्मरणतो दत्तात्रेयं नमामि तम्। सर्पवृश्चिकदष्टानां विषार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तम्। त्रिवोत्पातशमनं विविधारिष्टनाशकं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामि तम्। वैरादिकृतमन्त्रादिप्रयोगा यस्य कीर्तनां नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तम्। यच्छिष्यस्मरणात् सद्यो गतनष्टादिलभ्यते य ईशः सर्वस्त्राता दत्तात्रेयं नमामि तम्। जयलाभयशः कामदातुर्दत्तस्य यः स्तवं भोगमोक्षप्रदस्येमं पठेद्दत्तप्रियो भवेत्।